श्री राधा कृष्ण युगल स्तोत्रम। ओम श्री गणेशाय नमः। अनादिमाद्यं पुरुषोत्तमं श्रीकृष्णचन्द्रं चन्द्रं निजभक्तवत्सलं स्वयं तत्साङ्ख्यान्नपतिं परात्परं राधापतिं त्वां शरणं व्रजाम्यहम्। गोलोकनाथस्त्वमतीव लीलो लीलावतीयं निजलोकलीला। वैकुण्ठनाथोऽसि यदा त्वमेय लक्ष्मीस्तदेयं वृषभानुजाहि। त्वं रामचन्द्रो जनकात्मजेयं भूमौ हरिस्त्वं कमलालयेयम्। यज्ञावतारोऽसि यदा तदेयं श्रीदक्षिणास्त्रीप्रतिपत्निमुख्याः। त्वं नारसिंहोऽसि रमाहृदीयं नारायणस्त्वं च नरेण युक्तः। तदा त्वयं शान्तिरतीव साक्षाच्च एव याता च तवानुरूपा। त्वं ब्रह्मचेयं प्रकृतिस्तटस्था कालो यदेमां च विदुः प्रधानम्। महान्यदा त्वं जगदङ्कुरोऽसि राधा तदेयं सगुणा च माया। यदान्तरात्मा विदितश्चतुर्भिस्तदा त्वय्यं लक्षणरूपवृत्तिः। यदा विराङ्गदेहधर हस्तमेव तदाखिलं वा भुवि धारणेयम्। श्यामं च गौरं विदितं द्विधा महस्तवैव साक्षात् पुरुषोत्तमोत्तमम्। गोलोकधामाधिपतिं परेशं परात्परं त्वां शरणं व्रजाम्यहम्। सदा पठेद्यो युगलस्तवं परं गोलोकधामं परमं प्रयाति सः। इहैव सौन्दर्यसमृद्धिसिद्धयो भवन्ति तस्यापि निसर्गतः पुनः। श्री गर्ग संहितायाः ब्रह्म विरचितं श्री राधा कृष्ण युगल स्तोत्रम संपूर्णम्। अनादिमाद्यं पुरुषोत्तमं श्रीकृष्णचन्द्रं चन्द्रं निजभक्तवत्सलं स्वयं तत्साङ्ख्यान्नपतिं परात्परं राधापतिं त्वां शरणं व्रजाम्यहम्। गोलोकनाथस्त्वमतीव लीलो लीलावतीयं निजलोकलीला। वैकुण्ठनाथोऽसि यदा त्वमेय लक्ष्मीस्तदेयं वृषभानुजाहि। त्वं रामचन्द्रो जनकात्मजेयं भूमौ हरिस्त्वं कमलालयेयम्। यज्ञावतारोऽसि यदा तदेयं श्रीदक्षिणास्त्रीप्रतिपत्निमुख्याः। त्वं नारसिंहोऽसि रमाहृदीयं नारायणस्त्वं च नरेण युक्तः। तदा त्वयं शान्तिरतीव साक्षाच्च एव याता च तवानुरूपा। त्वं ब्रह्मचेयं प्रकृतिस्तटस्था कालो यदेमां च विदुः प्रधानम्। महान्यदा त्वं जगदङ्कुरोऽसि राधा तदेयं सगुणा च माया। यदान्तरात्मा विदितश्चतुर्भिस्तदा
त्वय्यं लक्षणरूपवृत्तिः यदा विराङ्गदेहधर हस्तमेव तदाखिलं वा भुवि धारणेयं श्यामं च गौरं विदितं द्विधा महस्तवैव साक्षात् पुरुषोत्तमोत्तमम् गोलोकधामाधिपतिं परेशं परात् परं त्वां शरणं व्रजाम्यहम् सदा पठेद्यो युगलस्तवं परं गोलोकधामं परमं प्रयाति सः इहैव सौन्दर्यसमृद्धिसिद्धयो भवन्ति तस्यापि निसर्गतः पुनः। श्री गर्ग संहितायाः ब्रह्म विरचितं श्री राधा कृष्ण युगल स्तोत्रम संपूर्णम्। अनादिमाद्यं पुरुषोत्तमं श्रीकृष्ण चन्द्रं निजभक्तवत्सलं स्वयं तत्साङ्ख्यान्नपतिं परात्परं राधापतिं त्वां शरणं व्रजाम्यहम् गोलोकनाथस्त्वमतीव लीलो लीलावतीयं निजलोकलीला वैकुण्ठनाथोऽसि यदा त्वमेय लक्ष्मीस्तदेयं वृषभानुजाहि त्वं रामचन्द्रो जनकात्मजेयं भूमौ हरिस्त्वं कमलालयेयम् यज्ञावतारोऽसि यदा तदेयं श्रीदक्षिणास्त्रीप्रतिपत्निमुख्याः त्वं नारसिंहोऽसि रमाहृदीयं नारायणस्त्वं च नरेण युक्तः तदा त्वयं शान्तिरतीव साक्षात् च एव याता च तवानुरूपा त्वं ब्रह्मचेयं प्रकृतिस्तटस्था कालो यदेमां च विदुः प्रधानम् महान्यदा त्वं जगदङ्कुरोऽसि राधा तदेयं सगुणा च माया यदान्तरात्मा विदितश्चतुर्भिस्तदा त्वय्यं लक्षणरूपवृत्तिः यदा विराङ्गदेहधर हस्तमेव तदाखिलं वा भुवि धारणेयं श्यामं च गौरं विदितं द्विधा महस्तवैव साक्षात् पुरुषोत्तमोत्तमम् गोलोकधामाधिपतिं परेशं परात् परं त्वां शरणं व्रजाम्यहम् सदा पठेद्यो युगलस्तवं परं गोलोकधामं परमं प्रयाति सः इहैव सौन्दर्यसमृद्धिसिद्धयो भवन्ति तस्यापि निसर्गतः पुनः। श्री गर्ग संहितायाः ब्रह्म विरचितं श्री राधा कृष्ण युगल स्तोत्रम संपूर्णम्। अनादिमाद्यं पुरुषोत्तमं श्रीकृष्ण चन्द्रं निजभक्तवत्सलं स्वयं तत्साङ्ख्यान्नपतिं परात्परं राधापतिं त्वां शरणं व्रजाम्यहम् गोलोकनाथस्त्वमतीव लीलो लीलावतीयं निजलोकलीला वैकुण्ठनाथोऽसि यदा त्वमेय लक्ष्मीस्तदेयं वृषभानुजाहि त्वं रामचन्द्रो जनकात्मजेयं
भूमौ हरिस्त्वं कमलालयेयम् यज्ञावतारोऽसि यदा तदेयं श्रीदक्षिणास्त्रीप्रतिपत्निमुख्याः त्वं नारसिंहोऽसि रमाहृदीयं नारायणस्त्वं च नरेण युक्तः तदा त्वयं शान्तिरतीव साक्षाच्च एव याता च तवानुरूपा त्वं ब्रह्म चेयं प्रकृतिस्तटस्था कालो यदेमां च विदुः प्रधानम् महान्यदा त्वं जगदङ्कुरोऽसि राधा तदेयं सगुणा च माया यदान्तरात्मा विदितश्चतुर्भिस्तदा त्वय्यं लक्षणरूपवृत्तिः यदा विराङ्गदेहधर अस्तमेव तदाखिलं वा भुवि धारणेयं श्यामं च गौरं विदितं द्विधा महस्तवैव साक्षात् पुरुषोत्तमोत्तमम् गोलोकधामाधिपतिं परेशं परात् परं त्वां शरणं व्रजाम्यहम् सदा पठेद्यो युगलस्तवं परं गोलोकधामं परमं प्रयाति सः इहैव सौन्दर्यसमृद्धिसिद्धयो भवन्ति तस्यापि निसर्गतः पुनः। श्री गर्ग संहितायाः ब्रह्म विरचितं श्री राधा कृष्ण युगल स्तोत्रम संपूर्णम्। अनादिमाद्यं पुरुषोत्तमं श्रीकृष्ण चन्द्रं निजभक्तवत्सलं स्वयं तत्साङ्ख्यान्नपतिं परात्परं राधापतिं त्वां शरणं व्रजाम्यहम् गोलोकनाथस्त्वमतीव लीलो लीलावतीयं निजलोकलीला वैकुण्ठनाथोऽसि यदा त्वमेय लक्ष्मीस्तदेयं वृषभानुजाहि त्वं रामचन्द्रो जनकात्मजेयं भूमौ हरिस्त्वं कमलालयेयम् यज्ञावतारोऽसि यदा तदेयं श्रीदक्षिणास्त्रीप्रतिपत्निमुख्याः त्वं नारसिंहोऽसि रमाहृदीयं नारायणस्त्वं च नरेण युक्तः तदा त्वयं शान्तिरतीव साक्षाच्च एव याता च तवानुरूपा त्वं ब्रह्म चेयं प्रकृतिस्तटस्था कालो यदेमां च विदुः प्रधानम् महान्यदा त्वं जगदङ्कुरोऽसि राधा तदेयं सगुणा च माया यदान्तरात्मा विदितश्चतुर्भिस्तदा त्वय्यं लक्षणरूपवृत्तिः यदा विराङ्गदेहधर अस्तमेव तदाखिलं वा भुवि धारणेयं श्यामं च गौरं विदितं द्विधा महस्तवैव साक्षात् पुरुषोत्तमोत्तमम् गोलोकधामाधिपतिं परेशं परात् परं त्वां शरणं व्रजाम्यहम् सदा पठेद्यो युगलस्तवं परं गोलोकधामं परमं प्रयाति सः
इहैव सौन्दर्यसमृद्धिसिद्धयो भवन्ति तस्यापि निसर्गतः पुनः। श्रीगर्ग संहितायाः ब्रह्मविरचितं श्रीराधाकृष्णयुगलस्तोत्रं सम्पूर्णम्। अनादिमाद्यं पुरुषोत्तमं श्रीकृष्णचन्द्रं निजभक्तवत्सलं स्वयं तत्साङ्ख्यान्नपतिं परात्परं राधापतिं त्वां शरणं व्रजाम्यहम्। गोलोकनाथस्त्वमतीव लीलो लीलावतीयं निजलोकलीला। वैकुण्ठनाथोऽसि यदा त्वमेय लक्ष्मीस्तदेयं वृषभानुजाहि। त्वं रामचन्द्रो जनकात्मजेयं भूमौ हरिस्त्वं कमलालयेयम्। यज्ञावतारोऽसि यदा तदेयं श्रीदक्षिणास्त्रीप्रतिपत्निमुख्याः। त्वं नारसिंहोऽसि रमाहृदीयं नारायणस्त्वं च नरेण युक्तः। तदा त्वयं शान्तिरतीव साक्षाच्च एव याता च तवानुरूपा। त्वं ब्रह्मचेयं प्रकृतिस्तटस्था कालो यदेमां च विदुः प्रधानम्। महान्यदा त्वं जगदङ्कुरोऽसि राधा तदेयं सगुणा च माया। यदान्तरात्मा विदितश्चतुर्भिस्तदा त्वय्यं लक्षणरूपवृत्तिः। यदा विराङ्गदेहधर हस्तमेव तदाखिलं वा भुवि धारणीयम्। श्यामं च गौरं विदितं द्विधा महस्तवैव साक्षात् पुरुषोत्तमोत्तमम्। गोलोकधामाधिपतिं परेशं परात्परं त्वां शरणं व्रजाम्यहम्। सदा पठेद्यो युगलस्तवं परं गोलोकधामं परमं प्रयाति सः। इहैव सौन्दर्यसमृद्धिसिद्धयो भवन्ति तस्यापि निसर्गतः पुनः। श्रीगर्ग संहितायाः ब्रह्मविरचितं श्रीराधाकृष्णयुगलस्तोत्रं सम्पूर्णम्। अनादिमाद्यं पुरुषोत्तमं श्रीकृष्णचन्द्रं निजभक्तवत्सलं स्वयं तत्साङ्ख्यान्नपतिं परात्परं राधापतिं त्वां शरणं व्रजाम्यहम्। गोलोकनाथस्त्वमतीव लीलो लीलावतीयं निजलोकलीला। वैकुण्ठनाथोऽसि यदा त्वमेय लक्ष्मीस्तदेयं वृषभानुजाहि। त्वं रामचन्द्रो जनकात्मजेयं भूमौ हरिस्त्वं कमलालयेयम्। यज्ञावतारोऽसि यदा तदेयं श्रीदक्षिणास्त्रीप्रतिपत्निमुख्याः। त्वं नारसिंहोऽसि रमाहृदीयं नारायणस्त्वं च नरेण युक्तः। तदा त्वयं शान्तिरतीव साक्षाच्च एव याता च तवानुरूपा। त्वं ब्रह्मचेयं प्रकृतिस्तटस्था कालो यदेमां च विदुः प्रधानम्। महान्यदा त्वं
दङ्कुरोऽसि राधा तदेयं सगुणा च माया यदान्तरात्मा विदितश्चतुर्भिस्तदा त्वय्यं लक्षणरूपवृत्तिः यदा विराङ्गदेहधर अस्तमेव तदाखिलं वा भुवि धारणेयं श्यामं च गौरं विदितं द्विधा महस्तवैव साक्षात् पुरुषोत्तमोत्तमम् गोलोकधामाधिपतिं परेशं परात् परं त्वां शरणं व्रजाम्यहम् सदा पठेद्यो युगलस्तवं परं गोलोकधामं परमं प्रयाति सः इहैव सौन्दर्यसमृद्धिसिद्धयो भवन्ति तस्यापि निसर्गतः पुनः। श्री गर्ग संहितायाः ब्रह्म विरचितं श्री राधा कृष्ण युगल स्तोत्रम संपूर्णम्। अनादिमाद्यं पुरुषोत्तमं श्रीकृष्ण चन्द्रं निज भक्तवत्सलं स्वयं तत्साङ्ख्यान्नपतिं परात्परं राधापतिं त्वां शरणं व्रजाम्यहम् गोलोकनाथस्त्वमतीव लीलो लीलावतीयं निजलोकलीला वैकुण्ठनाथोऽसि यदा त्वमेय लक्ष्मीस्तदेयं वृषभानुजाहि त्वं रामचन्द्रो जनकात्मजेयं भूमौ हरिस्त्वं कमलालयेयम् यज्ञावतारोऽसि यदा तदेयं श्रीदक्षिणास्त्रीप्रतिपत्निमुख्याः त्वं नारसिंहोऽसि रमाहृदीयं नारायणस्त्वं च नरेण युक्तः तदा त्वयं शान्तिरतीव साक्षात् च एव याता च तवानुरूपा त्वं ब्रह्मचेयं प्रकृतिस्तटस्था कालो यदेमां च विदुः प्रधानम् महान्यदा त्वं जगदङ्कुरोऽसि राधा तदेयं सगुणा च माया यदान्तरात्मा विदितश्चतुर्भिस्तदा त्वय्यं लक्षणरूपवृत्तिः यदा विराङ्गदेहधर अस्तमेव तदाखिलं वा भुवि धारणेयं श्यामं च गौरं विदितं द्विधा महस्तवैव साक्षात् पुरुषोत्तमोत्तमम् गोलोकधामाधिपतिं परेशं परात् परं त्वां शरणं व्रजाम्यहम् सदा पठेद्यो युगलस्तवं परं गोलोकधामं परमं प्रयाति सः इहैव सौन्दर्यसमृद्धिसिद्धयो भवन्ति तस्यापि निसर्गतः पुनः। श्री गर्ग संहितायाः ब्रह्म विरचितं श्री राधा कृष्ण युगल स्तोत्रम संपूर्णम्। अनादिमाद्यं पुरुषोत्तमं श्रीकृष्ण चन्द्रं निज भक्तवत्सलं स्वयं तत्साङ्ख्यान्नपतिं परात्परं राधापतिं त्वां शरणं व्रजाम्यहम् गोलोकनाथस्त्वमतीव लीलो लीलावतीयं निजलोकलीला
वैकुण्ठनाथोऽसि यदा त्वमेय लक्ष्मीस्तदेयं वृषभानुजाहि त्वं रामचन्द्रो जनकात्मजेयं भूमौ हरिस्त्वं कमलालयेयम् यज्ञावतारोऽसि यदा तदेयं श्रीदक्षिणास्त्रीप्रतिपत्निमुख्याः त्वं नारसिंहोऽसि रमाहृदीयं नारायणस्त्वं च नरेण युक्तः तदा त्वयं शान्तिरतीव साक्षाच्च एव याता च तवानुरूपा त्वं ब्रह्मचेयं प्रकृतिस्तटस्था कालो यदेमां च विदुः प्रधानम् महान्यदा त्वं जगदङ्कुरोऽसि राधा तदेयं सगुणा च माया यदान्तरात्मा विदितश्चतुर्भिस्तदा त्वय्यं लक्षणरूपवृत्तिः यदा विराङ्गदेहधर अस्तमेव तदाखिलं वा भुवि धारणीयं श्यामं च गौरं विदितं द्विधा महस्तवैव साक्षात् पुरुषोत्तमोत्तमम् गोलोकधामाधिपतिं परेशं परात् परं त्वां शरणं व्रजाम्यहम् सदा पठेद्यो युगलस्तवं परं गोलोकधामं परमं प्रयाति सः इहैव सौन्दर्यसमृद्धिसिद्धयो भवन्ति तस्यापि निसर्गतः पुनः। श्री गर्ग संहितायाः ब्रह्म विरचितं श्री राधा कृष्ण युगल स्तोत्रम संपूर्णम्। अनादिमाद्यं पुरुषोत्तमं श्रीकृष्ण चन्द्रं निजभक्तवत्सलं स्वयं तत्साङ्ख्याण्डपतिं परात्परं राधापतिं त्वां शरणं व्रजाम्यहम् गोलोकनाथस्त्वमतीव लीलो लीलावतीयं निजलोकलीला वैकुण्ठनाथोऽसि यदा त्वमेय लक्ष्मीस्तदेयं वृषभानुजाहि त्वं रामचन्द्रो जनकात्मजेयं भूमौ हरिस्त्वं कमलालयेयम् यज्ञावतारोऽसि यदा तदेयं श्रीदक्षिणास्त्रीप्रतिपत्निमुख्याः त्वं नारसिंहोऽसि रमाहृदीयं नारायणस्त्वं च नरेण युक्तः तदा त्वयं शान्तिरतीव साक्षाच्च एव याता च तवानुरूपा त्वं ब्रह्मचेयं प्रकृतिस्तटस्था कालो यदेमां च विदुः प्रधानम् महान्यदा त्वं जगदङ्कुरोऽसि राधा तदेयं सगुणा च माया यदान्तरात्मा विदितश्चतुर्भिस्तदा त्वय्यं लक्षणरूपवृत्तिः यदा विराङ्गदेहधर अस्तमेव तदाखिलं वा भुवि धारणीयं श्यामं च गौरं विदितं द्विधा महस्तवैव साक्षात् पुरुषोत्तमोत्तमम् गोलोकधामाधिपतिं परेशं परात् परं त्वां शरणं
व्रजाम्यहम् सदा पठेद्यो युगलस्तवं परं गोलोकधामं परमं प्रयाति सः इहैव सौन्दर्यसमृद्धिसिद्धयो भवन्ति तस्यापि निसर्गतः पुनः। श्री गर्ग संहितायाः ब्रह्म विरचितं श्री राधा कृष्ण युगल स्तोत्रम संपूर्णम्। अनादिमाद्यं पुरुषोत्तमं श्रीकृष्ण चन्द्रं निज भक्तवत्सलं स्वयं तत्साङ्ख्यान्नपतिं परात्परं राधापतिं त्वां शरणं व्रजाम्यहम् गोलोकनाथस्त्वमतीव लीलो लीलावतीयं निजलोकलीला वैकुण्ठनाथोऽसि यदा त्वमेय लक्ष्मीस्तदेयं वृषभानुजाहि त्वं रामचन्द्रो जनकात्मजेयं भूमौ हरिस्त्वं कमलालयेयम् यज्ञावतारोऽसि यदा तदेयं श्रीदक्षिणास्त्रीप्रतिपत्निमुख्याः त्वं नारसिंहोऽसि रमाहृदीयं नारायणस्त्वं च नरेण युक्तः तदा त्वयं शान्तिरतीव साक्षात् च एव याता च तवानुरूपा त्वं ब्रह्मचेयं प्रकृतिस्तटस्था कालो यदेमां च विदुः प्रधानम् महान्यदा त्वं जगदङ्कुरोऽसि राधा तदेयं सगुणा च माया यदान्तरात्मा विदितश्चतुर्भिस्तदा त्वय्यं लक्षणरूपवृत्तिः यदा विराङ्गदेहधर हस्तमेव तदाखिलं वा भुवि धारणेयं श्यामं च गौरं विदितं द्विधा महस्तवैव साक्षात् पुरुषोत्तमोत्तमम् गोलोकधामाधिपतिं परेशं परात्परं त्वां शरणं व्रजाम्यहम् सदा पठेद्यो युगलस्तवं परं गोलोकधामं परमं प्रयाति सः इहैव सौन्दर्यसमृद्धिसिद्धयो भवन्ति तस्यापि निसर्गतः पुनः। श्री गर्ग संहितायाः ब्रह्म विरचितं श्री राधा कृष्ण युगल स्तोत्रम संपूर्णम्। अनादिमाद्यं पुरुषोत्तमं श्रीकृष्ण चन्द्रं निज भक्तवत्सलं स्वयं तत्साङ्ख्यान्नपतिं परात्परं राधापतिं त्वां शरणं व्रजाम्यहम् गोलोकनाथस्त्वमतीव लीलो लीलावतीयं निजलोकलीला वैकुण्ठनाथोऽसि यदा त्वमेय लक्ष्मीस्तदेयं वृषभानुजाहि त्वं रामचन्द्रो जनकात्मजेयं भूमौ हरिस्त्वं कमलालयेयम् यज्ञावतारोऽसि यदा तदेयं श्रीदक्षिणास्त्रीप्रतिपत्निमुख्याः त्वं नारसिंहोऽसि रमाहृदीयं नारायणस्त्वं च नरेण युक्तः तदा त्वयं शान्तिरतीव साक्षात् च एव याता च तवानुरूपा
त्वं ब्रह्मचेयं प्रकृतिस्तटस्था कालो यदेमां च विदुः प्रधानम् महान्यदा त्वं जगदङ्कुरोऽसि राधा तदेयं सगुणा च माया यदान्तरात्मा विदितश्चतुर्भिस्तदा त्वय्यं लक्षणरूपवृत्तिः यदा विराङ्गदेहधर हस्तमेव तदाखिलं वा भुवि धारणेयं श्यामं च गौरं विदितं द्विधा महस्तवैव साक्षात् पुरुषोत्तमोत्तमम् गोलोकधामाधिपतिं परेशं परात् परं त्वां शरणं व्रजाम्यहम् सदा पठेद्यो युगलस्तवं परं गोलोकधामं परमं प्रयाति सः इहैव सौन्दर्यसमृद्धिसिद्धयो भवन्ति तस्यापि निसर्गतः पुनः। श्री गर्ग संहितायाः ब्रह्म विरचितं श्री राधा कृष्ण युगल स्तोत्रम संपूर्णम्। अनादिमाद्यं पुरुषोत्तमं श्रीकृष्ण चन्द्रं निजभक्तवत्सलं स्वयं तत्साङ्ख्याण्डपतिं परात्परं राधापतिं त्वां शरणं व्रजाम्यहम् गोलोकनाथस्त्वमतीव लीलो लीलावतीयं निजलोकलीला वैकुण्ठनाथोऽसि यदा त्वमेय लक्ष्मीस्तदेयं वृषभानुजाहि त्वं रामचन्द्रो जनकात्मजेयं भूमौ हरिस्त्वं कमलालयेयम् यज्ञावतारोऽसि यदा तदेयं श्रीदक्षिणास्त्रीप्रतिपत्निमुख्याः त्वं नारसिंहोऽसि रमाहृदीयं नारायणस्त्वं च नरेण युक्तः तदा त्वयं शान्तिरतीव साक्षात् च एव याता च तवानुरूपा त्वं ब्रह्मचेयं प्रकृतिस्तटस्था कालो यदेमां च विदुः प्रधानम् महान्यदा त्वं जगदङ्कुरोऽसि राधा तदेयं सगुणा च माया यदान्तरात्मा विदितश्चतुर्भिस्तदा त्वय्यं लक्षणरूपवृत्तिः यदा विराङ्गदेहधर हस्तमेव तदाखिलं वा भुवि धारणेयं श्यामं च गौरं विदितं द्विधा महस्तवैव साक्षात् पुरुषोत्तमोत्तमम् गोलोकधामाधिपतिं परेशं परात् परं त्वां शरणं व्रजाम्यहम् सदा पठेद्यो युगलस्तवं परं गोलोकधामं परमं प्रयाति सः इहैव सौन्दर्यसमृद्धिसिद्धयो भवन्ति तस्यापि निसर्गतः पुनः। श्री गर्ग संहितायाः ब्रह्म विरचितं श्री राधा कृष्ण युगल स्तोत्रम संपूर्णम्। अनादिमाद्यं पुरुषोत्तमं श्रीकृष्ण चन्द्रं निजभक्तवत्सलं स्वयं तत्साङ्ख्याण्डपतिं परात्परं
राधापतिं त्वां शरणं व्रजाम्यहम् गोलोकनाथस्त्वमतीव लीलो लीलावतीयं निजलोकलीला वैकुण्ठनाथोऽसि यदा त्वमेय लक्ष्मीस्तदेयं वृषभानुजाहि त्वं रामचन्द्रो जनकात्मजेयं भूमौ हरिस्त्वं कमलालयेयम् यज्ञावतारोऽसि यदा तदेयं श्रीदक्षिणास्त्रीप्रतिपत्निमुख्याः त्वं नारसिंहोऽसि रमाहृदीयं नारायणस्त्वं च नरेण युक्तः तदा त्वयं शान्तिरतीव साक्षात् च एव याता च तवानुरूपा त्वं ब्रह्मचेयं प्रकृतिस्तटस्था कालो यदेमां च विदुः प्रधानम् महान्यदा त्वं जगदङ्कुरोऽसि राधा तदेयं सगुणा च माया यदान्तरात्मा विदितश्चतुर्भिस्तदा त्वय्यं लक्षणरूपवृत्तिः यदा विराङ्गदेहधर हस्तमेव तदाखिलं वा भुवि धारणेयं श्यामं च गौरं विदितं द्विधा महस्तवैव साक्षात् पुरुषोत्तमोत्तमम् गोलोकधामाधिपतिं परेशं परात् परं त्वां शरणं व्रजाम्यहम् सदा पठेद्यो युगलस्तवं परं गोलोकधामं परमं प्रयाति सः इहैव सौन्दर्यसमृद्धिसिद्धयो भवन्ति तस्यापि निसर्गतः पुनः। श्री गर्ग संहितायाः ब्रह्मविरचितं श्री राधा कृष्ण युगल स्तोत्रं संपूर्णम्। अनादिमाद्यं पुरुषोत्तमं श्रीकृष्णचन्द्रं निजभक्तवत्सलं स्वयं तत्साङ्ख्यान्नपतिं परात्परं राधापतिं त्वां शरणं व्रजाम्यहम् गोलोकनाथस्त्वमतीव लीलो लीलावतीयं निजलोकलीला वैकुण्ठनाथोऽसि यदा त्वमेय लक्ष्मीस्तदेयं वृषभानुजाहि त्वं रामचन्द्रो जनकात्मजेयं भूमौ हरिस्त्वं कमलालयेयम् यज्ञावतारोऽसि यदा तदेयं श्रीदक्षिणास्त्रीप्रतिपत्निमुख्याः त्वं नारसिंहोऽसि रमाहृदीयं नारायणस्त्वं च नरेण युक्तः तदा त्वयं शान्तिरतीव साक्षात् च एव याता च तवानुरूपा त्वं ब्रह्मचेयं प्रकृतिस्तटस्था कालो यदेमां च विदुः प्रधानम् महान्यदा त्वं जगदङ्कुरोऽसि राधा तदेयं सगुणा च माया यदान्तरात्मा विदितश्चतुर्भिस्तदा त्वय्यं लक्षणरूपवृत्तिः यदा विराङ्गदेहधर हस्तमेव तदाखिलं वा भुवि धारणेयं श्यामं च गौरं विदितं द्विधा
महस्तवैव साक्षात् पुरुषोत्तमोत्तमम् गोलोकधामाधिपतिं परेशं परात् परं त्वां शरणं व्रजाम्यहम् सदा पठेद्यो युगलस्तवं परं गोलोकधामं परमं प्रयाति सः इहैव सौन्दर्यसमृद्धिसिद्धयो भवन्ति तस्यापि निसर्गतः पुनः। श्री गर्ग संहितायाः ब्रह्म विरचितं श्री राधा कृष्ण युगल स्तोत्रम संपूर्णम्। अनादिमाद्यं पुरुषोत्तमं श्रीकृष्ण चन्द्रं निजभक्तवत्सलं स्वयं तत्साङ्ख्यान्नपतिं परात्परं राधापतिं त्वां शरणं व्रजाम्यहम् गोलोकनाथस्त्वमतीव लीलो लीलावतीयं निजलोकलीला वैकुण्ठनाथोऽसि यदा त्वमेय लक्ष्मीस्तदेयं वृषभानुजाहि त्वं रामचन्द्रो जनकात्मजेयं भूमौ हरिस्त्वं कमलालयेयम् यज्ञावतारोऽसि यदा तदेयं श्रीदक्षिणास्त्रीप्रतिपत्निमुख्याः त्वं नारसिंहोऽसि रमाहृदीयं नारायणस्त्वं च नरेण युक्तः तदा त्वयं शान्तिरतीव साक्षात् च एव याता च तवानुरूपा त्वं ब्रह्मचेयं प्रकृतिस्तटस्था कालो यदेमां च विदुः प्रधानं महान्यदा त्वं जगदङ्कुरोऽसि राधा तदेयं सगुणा च माया यदान्तरात्मा विदितश्चतुर्भिस्तदा त्वय्यं लक्षणरूपवृत्तिः यदा विराङ्गदेहधर हस्तमेव तदाखिलं वा भुवि धारणेयं श्यामं च गौरं विदितं द्विधा महस्तवैव साक्षात् पुरुषोत्तमोत्तमम् गोलोकधामाधिपतिं परेशं परात् परं त्वां शरणं व्रजाम्यहम् सदा पठेद्यो युगलस्तवं परं गोलोकधामं परमं प्रयाति सः इहैव सौन्दर्यसमृद्धिसिद्धयो भवन्ति तस्यापि निसर्गतः पुनः। श्री गर्ग संहितायाः ब्रह्म विरचितं श्री राधा कृष्ण युगल स्तोत्रम संपूर्णम्। अनादिमाद्यं पुरुषोत्तमं श्रीकृष्ण चन्द्रं निजभक्तवत्सलं स्वयं तत्साङ्ख्यान्नपतिं परात्परं राधापतिं त्वां शरणं व्रजाम्यहम् गोलोकनाथस्त्वमतीव लीलो लीलावतीयं निजलोकलीला वैकुण्ठनाथोऽसि यदा त्वमेय लक्ष्मीस्तदेयं वृषभानुजाहि त्वं रामचन्द्रो जनकात्मजेयं भूमौ हरिस्त्वं कमलालयेयम् यज्ञावतारोऽसि यदा तदेयं श्रीदक्षिणास्त्रीप्रतिपत्निमुख्याः त्वं नारसिंहोऽसि रमाहृदीयं
नारायणस्त्वं च नरेण युक्तः तदा त्वयं शान्तिरतीव साक्षात् च एव याता च तवानुरूपा त्वं ब्रह्म चेयं प्रकृतिस्तटस्था कालो यदेमां च विदुः प्रधानम् महान्यदा त्वं जगदङ्कुरोऽसि राधा तदेयं सगुणा च माया यदान्तरात्मा विदितश्चतुर्भिस्तदा त्वय्यं लक्षणरूपवृत्तिः यदा विराङ्गदेहधर अस्तमेव तदाखिलं वा भुवि धारणेयं श्यामं च गौरं विदितं द्विधा महस्तवैव साक्षात् पुरुषोत्तमोत्तमम् गोलोकधामाधिपतिं परेशं परात् परं त्वां शरणं व्रजाम्यहम् सदा पठेद्यो युगलस्तवं परं गोलोकधामं परमं प्रयाति सः इहैव सौन्दर्यसमृद्धिसिद्धयो भवन्ति तस्यापि निसर्गतः पुनः। श्री गर्ग संहितायाः ब्रह्म विरचितं श्री राधा कृष्ण युगल स्तोत्रम संपूर्णम्। अनादिमाद्यं पुरुषोत्तमं श्रीकृष्ण चन्द्रं निजभक्तवत्सलं स्वयं तत्साङ्ख्यान्नपतिं परात्परं राधापतिं त्वां शरणं व्रजाम्यहम् गोलोकनाथस्त्वमतीव लीलो लीलावतीयं निजलोकलीला वैकुण्ठनाथोऽसि यदा त्वमेय लक्ष्मीस्तदेयं वृषभानुजाहि त्वं रामचन्द्रो जनकात्मजेयं भूमौ हरिस्त्वं कमलालयेयम् यज्ञावतारोऽसि यदा तदेयं श्रीदक्षिणास्त्रीप्रतिपत्निमुख्याः त्वं नारसिंहोऽसि रमाहृदीयं नारायणस्त्वं च नरेण युक्तः तदा त्वयं शान्तिरतीव साक्षात् च एव याता च तवानुरूपा त्वं ब्रह्म चेयं प्रकृतिस्तटस्था कालो यदेमां च विदुः प्रधानम् महान्यदा त्वं जगदङ्कुरोऽसि राधा तदेयं सगुणा च माया यदान्तरात्मा विदितश्चतुर्भिस्तदा त्वय्यं लक्षणरूपवृत्तिः यदा विराङ्गदेहधर अस्तमेव तदाखिलं वा भुवि धारणेयं श्यामं च गौरं विदितं द्विधा महस्तवैव साक्षात् पुरुषोत्तमोत्तमम् गोलोकधामाधिपतिं परेशं परात् परं त्वां शरणं व्रजाम्यहम् सदा पठेद्यो युगलस्तवं परं गोलोकधामं परमं प्रयाति सः इहैव सौन्दर्यसमृद्धिसिद्धयो भवन्ति तस्यापि निसर्गतः पुनः। श्री गर्ग संहितायाः ब्रह्म विरचितं श्री राधा कृष्ण युगल स्तोत्रम संपूर्णम्।
अनादिमाद्यं पुरुषोत्तमं श्रीकृष्णचन्द्रं निजभक्तवत्सलं स्वयं तत्साङ्ख्याण्डपतिं परात्परं राधापतिं त्वां शरणं व्रजाम्यहं गोलोकनाथस्त्वमतीव लीलो लीलावतीयं निजलोकलीला वैकुण्ठनाथोऽसि यदा त्वमेय लक्ष्मीस्तदेयं वृषभानुजाहि त्वं रामचन्द्रो जनकात्मजेयं भूमौ हरिस्त्वं कमलालयेयम् यज्ञावतारोऽसि यदा तदेयं श्रीदक्षिणास्त्रीप्रतिपत्निमुख्याः त्वं नारसिंहोऽसि रमाहृदीयं नारायणस्त्वं च नरेण युक्तः तदा त्वयं शान्तिरतीव साक्षाच्च एव याता च तवानुरूपा त्वं ब्रह्मचेयं प्रकृतिस्तटस्था कालो यदेमां च विदुः प्रधानम् महान्यदा त्वं जगदङ्कुरोऽसि राधा तदेयं सगुणा च माया यदान्तरात्मा विदितश्चतुर्भिस्तदा त्वय्यं लक्षणरूपवृत्तिः यदा विराङ्गदेहधर हस्तमेव तदाखिलं वा भुवि धारणेयं श्यामं च गौरं विदितं द्विधा महस्तवैव साक्षात् पुरुषोत्तमोत्तमम् गोलोकधामाधिपतिं परेशं परात्परं त्वां शरणं व्रजाम्यहम् सदा पठेद्यो युगलस्तवं परं गोलोकधामं परमं प्रयाति सः इहैव सौन्दर्यसमृद्धिसिद्धयो भवन्ति तस्यापि निसर्गतः पुनः। श्री गर्ग संहितायाः ब्रह्मविरचितं श्री राधा कृष्ण युगल स्तोत्रम संपूर्णम्। अनादिमाद्यं पुरुषोत्तमं श्रीकृष्णचन्द्रं निजभक्तवत्सलं स्वयं तत्साङ्ख्याण्डपतिं परात्परं राधापतिं त्वां शरणं व्रजाम्यहं गोलोकनाथस्त्वमतीव लीलो लीलावतीयं निजलोकलीला वैकुण्ठनाथोऽसि यदा त्वमेय लक्ष्मीस्तदेयं वृषभानुजाहि त्वं रामचन्द्रो जनकात्मजेयं भूमौ हरिस्त्वं कमलालयेयम् यज्ञावतारोऽसि यदा तदेयं श्रीदक्षिणास्त्रीप्रतिपत्निमुख्याः त्वं नारसिंहोऽसि रमाहृदीयं नारायणस्त्वं च नरेण युक्तः तदा त्वयं शान्तिरतीव साक्षाच्च एव याता च तवानुरूपा त्वं ब्रह्मचेयं प्रकृतिस्तटस्था कालो यदेमां च विदुः प्रधानम् महान्यदा त्वं जगदङ्कुरोऽसि राधा तदेयं सगुणा च माया यदान्तरात्मा विदितश्चतुर्भिस्तदा त्वय्यं लक्षणरूपवृत्तिः यदा विराङ्गदेहधर
हस्तमेव तदाखिलं वा भुवि धारणेयम् श्यामं च गौरं विदितं द्विधा महस्तवैव साक्षात् पुरुषोत्तमोत्तमम् गोलोकधामाधिपतिं परेशं परात् परं त्वां शरणं व्रजाम्यहम् सदा पठेद्यो युगलस्तवं परं गोलोकधामं परमं प्रयाति सः इहैव सौन्दर्यसमृद्धिसिद्धयो भवन्ति तस्यापि निसर्गतः पुनः। श्री गर्ग संहितायाः ब्रह्म विरचितं श्री राधा कृष्ण युगल स्तोत्रम संपूर्णम्। अनादिमाद्यं पुरुषोत्तमं श्रीकृष्ण चन्द्रं निजभक्तवत्सलं स्वयं तत्साङ्ख्यान्नपतिं परात्परं राधापतिं त्वां शरणं व्रजाम्यहम् गोलोकनाथस्त्वमतीव लीलावतीयं निजलोकलीला वैकुण्ठनाथोऽसि यदा त्वमेय लक्ष्मीस्तदेयं वृषभानुजाहि त्वं रामचन्द्रो जनकात्मजेयं भूमौ हरिस्त्वं कमलालयेयम् यज्ञावतारोऽसि यदा तदेयं श्रीदक्षिणास्त्रीप्रतिपत्निमुख्याः त्वं नारसिंहोऽसि रमाहृदीयं नारायणस्त्वं च नरेण युक्तः तदा त्वयं शान्तिरतीव साक्षाच्च एव याता च तवानुरूपा त्वं ब्रह्मचेयं प्रकृतिस्तटस्था कालो यदेमां च विदुः प्रधानम् महान्यदा त्वं जगदङ्कुरोऽसि राधा तदेयं सगुणा च माया यदान्तरात्मा विदितश्चतुर्भिस्तदा त्वय्यं लक्षणरूपवृत्तिः यदा विराङ्गदेहधर हस्तमेव तदाखिलं वा भुवि धारणेयम् श्यामं च गौरं विदितं द्विधा महस्तवैव साक्षात् पुरुषोत्तमोत्तमम् गोलोकधामाधिपतिं परेशं परात् परं त्वां शरणं व्रजाम्यहम् सदा पठेद्यो युगलस्तवं परं गोलोकधामं परमं प्रयाति सः इहैव सौन्दर्यसमृद्धिसिद्धयो भवन्ति तस्यापि निसर्गतः पुनः। श्री गर्ग संहितायाः ब्रह्म विरचितं श्री राधा कृष्ण युगल स्तोत्रम संपूर्णम्।